श्री महाकाली के 108 नाम ओम श्री महाकाल्यै नमो नमः ॐ श्रीकामधेनवे नमो नमः श्री कामस्वरूपायै नमो नमः श्री वरदायै नमो नमः श्री श्रीजगदानन्दकारिण्यै नमो नमः ॐ श्रीजगज्जीवमय्यै नमो नमः ॐ श्रीवज्रकङ्काल्यै नमो नमः ॐ शान्तायै नमो नमः ॐ सुधासिन्धुनिवासिन्यै नमो नमः ॐ निद्रायै नमो नमः तामस्यै नमो नमः ॐ श्रीनन्दिन्यै नमो नमः ॐ श्रीसर्वानन्दस्वरूपिण्यै नमो नमः ॐ परमानन्दरूपायै नमो नमः ॐ स्तुत्यायै नमो नमः ॐ पद्मालयायै नमो नमः ॐ श्री सदापूज्याय नमो नमः ॐ श्री सर्वप्रियङ्कर्त्र्यै नमो नमः ॐ श्री सर्वमङ्गलायै नमो नमः ॐ श्री श्रीपूर्णाय नमो नमः ॐ श्रीविलासिन्यै नमो नमः श्री अमोघायै नमो नमः ॐ भोगवत्यै नमो नमः ॐ सुखदायै नमो नमः ॐ निष्कामायै नमो नमः ॐ मधुकैटभहन्त्र्यै नमो नमः ॐ महिषासुरघातिन्यै नमो नमः ॐ रक्तबीजविनाशिन्यै नमो नमः ॐ नरकान्तकाय नमो नमः ॐ श्री उग्रचण्डेश्वर्यै नमो नमः ॐ क्रोधिन्यै नमो नमः ॐ श्री उग्रप्रभायै नमो नमः श्रीचामुण्डायै नमो नमः ॐ श्रीखड्गपालिन्यै नमो नमः ॐ श्रीभास्वरासुर्यै नमो नमः ॐ शत्रुमर्दिन्यै नमो नमः ॐ श्रीरणपण्डितायै नमो नमः ॐ श्रीरक्तदन्तिकायै नमो नमः ॐ रक्तप्रियायै नमो नमः ॐ कपालिन्यै नमो नमः ॐ गुरुकुलविरोधिन्यै नमो नमः ॐ कृष्णदेहायै नमो नमः ॐ नरमुण्डस्रजायै नमो नमः ओम श्री श्रीगलत्रुधिरभूषणाय नमो नमः ॐ प्रेतनृत्यपरायणायै नमो नमः ॐ लोलजिह्वायै नमो नमः ॐ श्रीकुण्डलिन्यै नमो नमः ॐ नागकन्यायै नमो नमः ॐ श्रीपतिव्रतायै नमो नमः ॐ श्री श्रीशिवसङ्गिन्यै नमो नमः ॐ श्री विसङ्ग्यै नमो नमः ॐ श्री भूतपतिप्रियायै नमो नमः ॐ श्री श्रीप्रेतभूमिकृतालयायै नमो नमः ॐ दैत्येन्द्रमर्दिन्यै नमो नमः ॐ श्रीचन्द्रस्वरूपिण्यै नमो नमः ॐ श्रीप्रसन्नपद्मवदनाय नमो नमः ॐ श्री स्मेरवक्त्रायै नमो नमः ॐ श्री सुलोचनायै नमो नमः ॐ श्री सुदन्त्यै नमो नमः ॐ श्री सिन्दूरारुणमस्तकायै नमो नमः ॐ श्री श्रीसुकेश्यै नमो नमः ॐ श्री स्मितहास्यायै नमो नमः ॐ श्री श्रीमहत्कुचायै नमो नमः ॐ श्री प्रियभाषिण्यै नमो नमः श्री सुभाषिण्यै नमो नमः ॐ श्रीमुक्तकेश्यै नमो नमः ॐ चन्द्रकोटिसमप्रभायै नमो नमः ॐ श्री अगाधरूपिण्यै नमो नमः ॐ मनोहरायै नमो नमः ॐ श्री मनोरमायै नमो नमः ॐ श्री वश्यायै नमो नमः ॐ श्री सर्वसौन्दर्यनिलयायै नमो नमः ॐ श्री रक्तायै नमो नमः ॐ श्री श्रीस्वयम्भुकुसुमप्राणायै नमो नमः ॐ श्री श्रीस्वयम्भुकुसुमोन्मदायै नमो नमः ॐ श्री शुक्रपूज्यायै नमो नमः ॐ श्री शुक्रस्थायै नमो नमः ॐ श्री शुक्रात्मिकायै नमो नमः ॐ श्री शुक्रनिन्दकनाशिन्यै नमो नमः ॐ निशुम्भशुम्भसंहन्त्यै नमो नमः ॐ श्री बन्धिमण्डलमध्यस्थाय नमो नमः ॐ श्रीवीरजनन्यै नमो नमः ॐ श्रीत्रिपुरमालिन्यै नमो नमः ॐ श्रीकराल्यै नमो नमः ॐ पाशिन्यै नमो नमः ॐ श्री घोररूपायै नमो नमः ॐ श्री घोरदंष्ट्रायै नमो नमः ॐ श्री चण्ड्यै नमो नमः ॐ श्री सुमत्यै नमो नमः ॐ श्री पुण्यदायै नमो नमः ॐ श्री तपस्विन्यै नमो नमः ॐ श्री क्षमायै नमो नमः ॐ श्री श्रिण्यै नमो नमः ॐ श्री शुद्धायै नमो नमः ॐ श्री सर्वेश्वर्यै नमो नमः ॐ श्री गरिष्ठायै नमो नमः ॐ श्री श्रीजयशालिन्यै नमो नमः ॐ श्री श्रीचिन्तामणय नमो नमः ॐ श्री अद्वैतभोगिन्यै नमो नमः ॐ श्री श्रीयोगेश्वर्यै नमो नमः ॐ श्री भोगधारिण्यै नमो नमः ॐ श्री भक्तभावितायै नमो नमः ॐ श्रीसाधकानन्दसन्तोषायै नमो नमः ॐ भक्तवत्सलायै नमो नमः ॐ श्रीभक्तानन्दमय्यै नमो नमः ॐ श्रीभक्तशङ्कर्यै नमो नमः ॐ भक्तिसंयुक्तायै नमो नमः ॐ श्रीनिष्कलङ्कायै नमो नमः साक्षात् श्री, श्री निर्मला श्रीनिर्मलादेव्यै नमो नमः श्री भद्रकाली श्रीभद्रकालीकवचम् ओ गणेशाय नमः नारद उवाच कवचं श्रोतुमिच्छामि ताञ्च विद्यान्दशाक्षरीं नाथत्वत्तो हि सर्वज्ञ भद्रकाल्याश्च साम्प्रतं नारायण उवाच शृणुनारदवक्ष्यामि महाविद्यां दशाक्षरीम् गोपनीयञ्च कवचम् त्रिषु लोकेषु दुर्लभम् ॐ ह्रीं श्रीं क्लीं कालिकायै स्वाहेति च दशाक्षरीम् दुर्वासाहिदौराज्ञे पुष्करे सूर्यपर्वणि दशलक्षजपेनैव मन्त्रसिद्धि पुरा पञ्चलक्षजपेनैव पठन् कवचमुत्तमम् बभूव सिद्धकवचोऽप्ययोध्या माजगामसः कृत्स्नां हि पृथिवीं जिज्ञे कवचस्य प्रसादतः नारद उवाच श्रुता दशाक्षरी विद्या त्रिषु लोकेषु दुर्लभा अधुना श्रोतुमिच्छामि कवचं ब्रूहि मे प्रभो नारायण उवाच वक्षामि विप्रेन्द्र कवचं परमाद्भुतं नारायणेन यद्दत्तं कृपया शूलिने पुरा त्रिपुरस्य वधे घोरे शिवस्य विजयाय च तदेव शूलिना दत्तं पुरा दुर्वाससे मुने दुर्वाससा च यद्दत्तं यमहात्मने अतिगुह्यतरन्तत्वं सर्वमन्त्रौघविग्रहम् ॐ ह्रीं श्रीं क्लीं कालिकायै स्वाहा मे पातु मस्तकम् क्लीं कपालं सदा पातु ह्रीं ह्रीं ह्रीमितिलोचने ॐ ह्रीं त्रिलोचने स्वाहा नासिकां मे सदावतु क्लीं कालिके रक्ष रक्ष स्वाहा दन्तान् सदावतु क्लीं भद्रकालिके स्वाहा पातु मेधरयुग्मकम् ॐ ह्रीं ह्रीं क्लीं कालिकायै स्वाहा कण्ठं सदावतु ॐ ह्रीं कालिकायै स्वाहा कर्णयुग्मं सदावतु ॐ क्रीं ीं क्लीं काल्यै स्वाहा स्कन्धं पातु सदा मम ॐ क्रीं भद्रकाल्यै स्वाहा मम वक्षः सदावतु ॐ क्लीं कालिकायै स्वाहा मम नाभिं सदावतु ॐ ह्रीं कालिकायै स्वाहा मम पृष्ठं सदावतु रक्तबीजविनाशिन्यै स्वाहा हस्तौ सदावतु ॐ ह्रीं क्लीं मुण्डमालिन्यै स्वाहा पादौ सदावतु ॐ ह्रीं चामुण्डायै स्वाहा सर्वाङ्गं मे सदावतु प्राच्यां पातु महाकाली चाग्नेय्यां रक्तदन्तिका दक्षिणे पातु चामुण्डा नैवृत्यां पातु कालिका श्यामा च वारुणे पातु वायव्यां पातु चण्डिका उत्तरे विकटास्यां चाप्यैशान्यां साट्टहासिनी पातुर्ध्वं लोलजिह्वासा मायाद्या पात्वधः सदा जले स्थले चान्तरिक्षे पातु विश्वप्रसुः सदा इति ते कथितं वत्स सर्वमन्त्रौघविग्रहम् सर्वेषां कवचानाञ्च सारभूतं परात्परम् सप्तद्वीपेश्वरो राजा सुचन्द्रोऽस्य प्रसादतः कवचस्य प्रसादेन मान्धाता पृथिवी प्रचेतालोमशश्चैव यतः सिद्धो बभूवः यतो हि योगिनां श्रेष्ठः सौभरि पिप्पलायनः यदि सर्वसिद्धीश्वरो भवेत् महादानानि सर्वाणि तपंस्यैवं व्रतानि च निश्चितम् कवचस्यास्य कलान्नार्हन्ति षोडशीम् इदं कवचमज्ञात्वा भजेत् कालीन् जगत्प्रसू शतलक्षम् प्रजप्तोऽपि न मन्त्रसिद्धिदायकः इति श्रीब्रह्मवैवर्तमहापुराणे गणपतिखण्डे नारदनारायणसंवादे भद्रकालीकवचनिरूपणं नाम सप्तत्रिंशोऽध्यायः साक्षात् श्री आदिशक्ति माताजी श्री मला देव्यै नमो